शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। ॐ असंख्ययो प्रमेयात्मा विशिष्टशिष्टकृच्छुञ्चिः सिद्धार्थसिद्धसङ्कल्पसिद्धिदसिद्धिसाधनः। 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 ॐ असङ्ख्ययो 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 प्रमेयात्मा विशिष्टशिष्टकृच्छुञ्चिः। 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 सिद्धार्थसिद्धसङ्कल्पसिद्धिदसिद्धिसाधनः। ॐ असङ्ख्ययो प्रमेयात्मा विशिष्टशिष्टकृच्छुञ्चिः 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 सिद्धार्थसिद्धसङ्कल्पसिद्धिदसिद्धिसाधनः। ॐ नमः इति।